8th shloka. न जाग्रन्न मे, न जाग्रन्न मे, स्वप्नको वा, स्वप्नको वा, सुषुप्तिः, सुषुप्तिः, न विश्वो, न विश्वो, न वा तैजसः, न वा तैजसः, प्राज्ञको वा, प्राज्ञको वा, अविद्यात्मकत्वात्, अविद्यात्मकत्वात्, त्रयाणां, त्रयाणां, तुरीयः, तुरीयः, तदेकोऽवशिष्टः शिवः केवलोऽहम्, तदेकोऽवशिष्टः शिवः केवलोऽहम्। With tune. न जाग्रन्न मे स्वप्नको वा सुषुप्तिः, न जाग्रन्न मे स्वप्नको वा सुषुप्तिः, न विश्वो न वा तैजसः प्राज्ञको वा, न विश्वो न वा तैजसः प्राज्ञको वा, अविद्यात्मकत्वात् त्रयाणां तुरीयः, अविद्यात्मकत्वात् त्रयाणां तुरीयः, तदेकोऽवशिष्टः शिवः केवलोऽहम्, तदेकोऽवशिष्टः शिवः केवलोऽहम्। Full shloka. न जाग्रन्न मे स्वप्नको वा सुषुप्तिः, न विश्वो न वा तैजसः प्राज्ञको वा, अविद्यात्मकत्वात् त्रयाणां तुरीयः, तदेकोऽवशिष्टः शिवः केवलोऽहम्, तदेकोऽवशिष्टः शिवः केवलोऽहम्।